साध्वी कथं सा च बभूवः तुलसी पुत्रसम्भूता का वा सा पूर्वजन्मनि कथमेतादृशी देवी वृक्षत्वं समवापः कथं साप्यसुरग्रस्ता सम्बभूव तपस्विनी। श्रीनारायण उवाच धर्मध्वजस्य पत्नी च माधवीति च विश्रुता नृपेण सार्धं सा रामे रेमे च गन्धमादने शुभे क्षणे शुभदिने शुभयोगे च संयुते शुभलग्ने शुभांशे च शुभस्वामिग्रहान्विते कार्तिकी पूर्णिमायां तु सितवारे च पद्मजा सुषावसा च पद्मांशां पद्मिनीं तां मनोहरां पीतचम्पकवर्णाभां सुन्दरीं